जय ओम हरे अम्मा शिरसा पुरुषा सत्वोजा सागवाद सबूनि गुंत्रवस्वाति तिष्ठत संवलम्मा वरख एवेद गुं सर्वम् यत भूतं यच भाव्यं माहुताम तत्शेषानो जगन्मलेनातिरोहति एतावानसि महिमातो जायाश पुरुषावादोष विश्वाभूतानि त्रिपादशामतं दिवे त्रिपादोर्बहुदयत पुरुषापादोत्तेहा भवत्पुनः ततो व्यखं विक्रामतपानतने अभिततो विराड जायति विराजो अधिपुरुषः सजातो अतिरेषदपश्चाद भूमिमतो पुरा तस्मादज्ञात सर्वतरिचा सामानि जगिरे चन्दगुंसि जगिरे तस्माद्याजुत्तरस्मा दजायता तस्मादस्वा अजायन्त एके चोभयादता गावो जगिरे तस्माज्जाता अजावयः तं यज्ञं वह्नि प्रोक्षम् पुरुषमजातमगता तेन देवा अयजन्त साध्यारिखयश्च जतपुरुषं व्यतधोकतिधा व्यकल्पयन्नामुखं किमस्यासीत किं बाहो किमूरोपादा उचेते ब्रह्मणोऽसि मुखमासीत् बाहो राजन्यः कृतावुरो तदस्य वैश्य पद्भ्यां वं सूत्रो अजायत चन्द्रमः मनसो जात चक्षुः सूर्यो अजायत श्रोताद्वायश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगो शिष्णोजोः समवर्तत पद्भ्यां भूमिति सा प्रोतान्तत लोकान्न कल्पयन्न जतपुरुषेण विषादेव जगिमतन्वत वसन्तोषासीदाज्यं ग्रीष्मे धाम शरदवे सप्तस्य सप्तसन्दागताः देवा यज्ञं तन्वान अवधानन पुरुषं वसुं मा जगेन जगिमयजन्त देवतानि धर्माणि प्रथमान् न्यासन्नाते हनाकं महिमानः सजन्त यत पूर्वे साध्यासन्ति देवाः अदाभ्यासं भेते पृथिव्यरसा च विश्वकर्मण समवर्तताग्रे तुष्टानि ददरोपदेव त्वमाजानमग्रे वेदाहमेतं पुरुषं जगत शिवेन वचसा त्वागिरिसा च वदामसि यथा न सर्वमिज जगत् अधियोक्ता तधियोक्ता प्रथमो देव्यो विहितहि सर्वाञ्चयान् धन्यवधराचिह परासु असयास्तम्रो अरो ओडो ओरो सुरतमङ्गला हे चैना गुङ्गरुद्रा आवितोषितो ओम हरे अम्मा श्रीकृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः सच्चिदानन्दरूपाय विश्वदपत्यादिहेतवे तापत्रे विनाशाय श्रीकृष्णाय वयं नमः कपड़ा लाओ ओम हरे अम्मा श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेवा श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेवा
હે નાથ નારાયણ વાસુદેવા હે નાથ નારાયણ વાસુદેવા શ્રી કૃષ્ણ ગોવિંદ હરે મુરારે હે નાથ નારાયણ વાસુદેવા શ્રી કૃષ્ણ ગોવિંદ હરે મુરારે હે નાથ નારાયણ વાસુદેવા હે નાથ નારાયણ વાસુદેવા હે નાથ બંધ કરો